ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति अग्निर्वा अपाम् आयतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति वायुर्वा अपाम् आयतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति असौ वै तपनपाम् आयतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा मुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति चन्द्रमा वा अपाम् आयतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति नक्षत्राणि वा अपाम् आयतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति पर्जन्यो वा अपाम् आयतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति संवत्सरो वा अपाम् आयतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोकाः अप्सु प्रतिष्ठिताः तदेषा अभ्यनुता इति। ओम शांति शांति शांति।